अनुवाकम्वन् ॐ नमो भगवते रुद्राय ॐ नं नमस्ते रुद्रवर्यव उतोतशमे नमः नमस्ते अस्तु धन्वरे बाहुभ्य उतते नमः या तैष शिव तवा शिवं बभुवते धनुः शिवा शरव्याया तव तया डो रुद्रमृदया या ते रुद्रशिवा तनोरघोरापापकाशिनी तयानस्तनुवाशन्तीः याभिषिशन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरु माहि पुरुषं जगत् शिवे न वचसा त्वा गिरिशाच्चावदामसि यथा न सर्वविच्छगदयक्ष्मुं सुमदा असत अथ्यवोचनधिमक्ता प्रथमो दैव्योऽभिषक् ही खुश सर्वा अभयत सर्वा आश्चयु धन्य अस व्यस्ता अरुन न उत बप्रुसु मंगला ये चेबाव रुद्रा अभि तो दीक्षता सहस्रशो वै शुे नही बहे असौ व्यो वसर्पतिरीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नु न हार्यः उतैनं विश्वा भूता दिसतुष्टो नुरयातिदः नमो अस्तु नीलग्रीवायसहस् राक्षाय मिधुषे ए अथोये अस्य सत्त्वादोहदे

ेशवाभुर या ते हेतिधुष्ट महस्ते बभूवते धनु तया स्म विश्वतस्तमया पिफुज नमस्ते अस्तु नमस्ते अस्वायु नातताय तृष्ण उुत ते नमो बहुत तव तन्वे हरिते थन्वनो हेतिस्मा विश्व अथो युधिस्तारे अस्मिधेत शभवे नम नमस्ते भगवद्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाङ्कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमद्महादेवाय नमः प्लीज् सब्स्क्रैब् टु युवर्स् चानल्